मित्राणि नमो नमः। वयं किरातार्जुनीयस्य प्रथमसर्गस्य अध्ययनं कुर्वन्तः स्मः। तत्र प्रथमे सर्गे त्रयाणां छन्दसां प्रयोगः कृतः अस्ति। तत्र छन्दः नाम किं, छन्दांसि कति सन्ति, छन्दसि का व्यवस्था भवति, छन्दसां ज्ञानाय के विषयाः ज्ञातव्याः इत्यादिकं वयम् अस्मिन् पाठे स्थूलरूपेण अवगन्तुं प्रयत्नं करिष्यामः। छात्राः, संस्कृतव्यवहारे गद्यं पद्यं च इति रचनायाः प्रकारद्वयम् आधिक्येन दृश्यते। सामान्येन छन्दोरहिता रचना गद्यम् इति कथ्यते। छन्दस्सहिता रचना तु पद्यम् इत्युच्यते। छन्दस् इति छदधातोः निष्पन्नम्। छन्दस् शब्दस्य आनन्दप्रदम् इति प्रसिद्धः अर्थः अस्ति। उक्तञ्च केनचित् छन्दोविदा चित्ताह्लादजनकं छन्दः इति। मित्राणि, अर्थस्य अवगमनं विना अपि संस्कृतगीतश्लोक आदीनां श्रवणमात्रेण एव वयम् आह्लादिताः भवामः। यतः लयेन तालेन च युक्तः ध्वनिः मनुष्यस्य हृदये आनन्दस्य अनुभूतिं कारयति। अतः एव संसारे सर्वे वेदाः छन्दोबद्धाः प्रकटिताः स्युः। वेदमन्त्राः बाहुल्येन छन्दोपनिबद्धाः सन्ति इति कारणेन कालान्तरे वेदशब्दस्य पर्यायशब्दरूपेण छन्दः इति शब्दः प्रयुक्तः स्यात्। लोके छन्दश्शास्त्रम् आचार्यः पिङ्गलः आनीतवान् इत्यतः छन्दश्शास्त्रप्रणेता आचार्यः पिङ्गलः मन्यते। अधुना छन्दोमञ्जरी वृत्तरत्नाकरादयः यावन्तः छन्दोग्रन्थाः दृश्यन्ते ते सर्वेपि आचार्यपिङ्गलस्य छन्दस्सूत्राणि आधारीकृत्यैव रचिताः सन्ति। छात्राः, संस्कृतवाङ्मये उच्चारणनियमनं यथा पाणिनीयशिक्षादिभिः शिक्षाभिः क्रियते, वर्णशब्दपदवाक्यनियमनं यथा व्याकरणादिशास्त्रैः क्रियते, तथैव अक्षरनियमनं छन्दश्शास्त्रेण क्रियते। अक्षराणां नियमनं कदाचित् निश्चितया विशिष्टया संख्यया, कदाचित् लघुगुरुक्रमेण, कदाचित् मात्रागणनया च भवति। पारिभाषिकशब्दपरिचयः। छात्राः, प्रत्येकम् अपि शास्त्रे केचन पारिभाषिकाः शब्दाः भवन्ति, येषाम् अवगमनेन विना तत्तच्छास्त्रेषु प्रवेशः न शक्यते। यथा न्यायशास्त्रे अनुयोगिता, प्रतियोगिता, अवच्छेदक इत्यादयः, व्याकरणशास्त्रे इत्, पद, सवर्ण, उपधा इत्यादयः। एवमेव छन्दश्शास्त्रेऽपि पद्य, लघु, गुरु, यति, गण इत्यादयः अनेके पारिभाषिकाः शब्दाः सन्ति। तेषु केषाञ्चन प्रसिद्धानां पारिभाषिकशब्दानां परिचयम् अत्र वयं प्राप्स्यामः। पद्यम् अर्थात् श्लोकः। पद्यं चतुष्पदी भवति, अर्थात् सर्वेषु अपि पद्येषु चत्वारः पादाः भवन्ति। यथा त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव।
अत्र त्वमेव माता च पिता त्वमेव इति प्रथमः पादः, त्वमेव बन्धुश्च सखा त्वमेव इति द्वितीयः पादः, त्वमेव विद्या द्रविणं त्वमेव इति तृतीयः पादः, त्वमेव सर्वं मम देवदेव इति तु चतुर्थः पादः। एवमेव प्रतिपद्यम् अवगन्तव्यम्। पद्यभेदाः। छात्राः, एतच्च चतुष्पादेन युक्तं पद्यम् अपि वृत्तं जातिः इति द्विविधं भवति। तत्र वृत्तम् अक्षरैः नियन्त्रितं भवति, अर्थात् तत्र निश्चितसंख्याकाः निर्धारिताश्च वर्णाः भवन्ति। यथा उपेन्द्रवज्रायुतं पद्यम् उपरि दर्शितं, तत्र प्रतिपादम् 11 अक्षराणि भवेयुः, तथा च उपेन्द्रवज्राजतजास्ततो गौ इति लक्षणे उक्तेन क्रमेण वर्णाः स्युः इति नियमः वर्तते। यतः इदं पद्यम् अक्षरनियन्त्रितम् अस्ति, अतः इदं वृत्तम् इति उच्यते। जातिस्तु मात्राभिर्नियन्त्रिता भवति, अर्थात् तत्र निश्चितसंख्याकाः मात्राः भवन्ति, यथा आर्यादिः जातिः। छात्राः, अस्माकं प्रकृते ग्रन्थे जातिपद्यानि न सन्ति इति कारणेन अत्र जातेः चर्चा न क्रियते। वृत्तस्य भेदाः। छात्राः, वृत्तम् अक्षरैः नियन्त्रितं भवति इति उक्तम्। तच्च वृत्तं समम्, अर्धसमं, विषमञ्च इति त्रिविधं भवति। समवृत्तं। छात्राः, पद्यस्य चतुर्षु अपि पादेषु छन्दसः लक्षणं यदि समानरूपेण सङ्घटते तर्हि तत्पद्यं समवृत्तं भवति। यथा उपेन्द्रवज्रावृत्तयुक्तं पूर्वोक्तं त्वमेव माता च पिता त्वमेव इति पद्यम्। तत्र प्रतिपादम् अर्थात् चतुर्षु अपि पादेषु 11 अक्षराणि सन्ति, तथा च तत्र प्रतिपादम् अपि उपेन्द्रवज्रायाः लक्षणे उक्तेन क्रमेण वर्णाः सन्ति, अतः तत्पद्यं समवृत्तम् इति कथ्यते। प्रकृतस्य किरातार्जुनीयम् इति काव्यस्य प्रथमसर्गे आरम्भतः 44 पद्यानि समवृत्तानि सन्ति। अर्धसमवृत्तं। छात्राः, यस्य पद्यस्य प्रथमे तृतीये च पादे कश्चन नियमः, द्वितीये चतुर्थे च पादे अपरः कश्चन नियमः यदि भवति तर्हि तत्पद्यम् अर्धसमवृत्तम् इति उच्यते। उपचित्रं, द्रुतमध्या, भद्रविराट्, वेगवती, हरिणप्लुता, पुष्पिताग्रा इत्येतेषां छन्दसां लक्षणानि येषु पद्येषु सङ्घटन्ते तानि अर्धसमवृत्तानि भवन्ति। प्रकृते तु 45तमं पद्यम् अर्धसमवृत्तम् इति अस्ति। विषमवृत्तं। यस्य पद्यस्य 4 अपि पादाः यदि भिन्नभिन्नलक्षणैः युक्ताः भवन्ति तर्हि तत्पद्यं विषमवृत्तम् इति उच्यते। यतः अस्माकम् अस्मिन् ग्रन्थे विषमवृत्तानि न सन्ति, अतः ग्रन्थान्तरेभ्यः तानि ज्ञातव्यानि। यतिः। छात्राः, समग्रस्य पद्यस्य एकेन श्वासेन उच्चारणे कदाचित् कष्टं भवितुम् अर्हति, अथवा एकश्वासेन कथनेन पद्यानां मधुरता अपि नष्टा भवितुम् अर्हति। अतः मध्ये मध्ये जिह्वायाः विश्रान्तिः अपेक्षिता भवति। एषा विश्रान्तिः एव यतिः इति उच्यते। यतिस्थानं। छात्राः,
श्लोकेषु निर्धारिते स्थाने यतिः अर्थात विश्रान्तिः करणीया इति तु ज्ञातं, परन्तु सा यतिः कुत्र भवेत्? अधुना उच्यते। क्वचित् छन्दसां लक्षणेषु एव भोगी लोक अब्धिभूत रस सूर्यादिभिः लोके प्रसिद्धैः शब्दैः यतिः सूचिता भवति। यथा प्रकृतग्रन्थस्य 46तमे पद्ये मालिनी छन्दः अस्ति। तस्याः लक्षणं ननमययुतेयं मालिनी भोगिलोकैः इति अस्ति। अत्र लक्षणे यतिसूचकौ भोगिलोकौ शब्दौ स्तः। भोगिनः अर्थात तक्षकादयः सर्पाः एते 8 प्रसिद्धाः सन्ति। लोकास्तु 7 प्रसिद्धाः सन्ति। अतः अस्य लक्षणस्य उच्चारणे एतल्लक्षणयुतानां श्लोकानाम् उच्चारणे वा 8मे 7मे च अक्षरे यतिः स्वीकरणीया। यत्र एतादृशाः संज्ञाशब्दाः सूचिताः न सन्ति तत्र पादान्ते श्लोकार्धे वा यतिः भवति। लघुः गुरुः च। छात्राः व्याकरणादिशास्त्रे स्वरवर्णानां लघुः गुरुश्च इति संज्ञाद्वयं प्रसिद्धम् अस्ति। अत्र छन्दश्शास्त्रे तु अनयोः ज्ञानेन विना अग्रे गन्तुम् एव न शक्यते। अतः अधुना लघुगुरुविचारं कुर्मः। तत्रादौ गुरुविचारं कुर्मः। अनुस्वारेण युक्तः स्वरवर्णः गुरुसंज्ञकः भवति। यथा संस्कृतम् इत्यत्र सकारोत्तरवर्ती अकारः अनुस्वारेण युक्तः अस्ति, अतः सः गुरुसंज्ञकः अस्ति। छात्राः अत्र अनुस्वारः इति अनुनासिकस्य अपि उपलक्षकम् अस्ति। तेन संस्कृतम् इत्यत्र इति अपि गुरुसंज्ञकः चिन्तनीयः। विसर्गयुक्तः स्वरः अपि गुरुसंज्ञकः भवति। यथा रामः इत्यत्र मकारोत्तरवर्ती अकारः विसर्गेण युक्तः अस्ति इति कारणेन गुरुसंज्ञकः भवति। दीर्घः स्वरः अपि गुरुसंज्ञकः भवति। यथा रामः इत्यत्र रेफोत्तरवर्ती आकारः दीर्घः अस्ति इत्यतः गुरुसंज्ञकः भवति। अत्र दीर्घः इति पदं प्लुतस्यापि उपलक्षकम् अस्ति। यस्मात् स्वरात् परे द्वयोः अथवा ततः अधिकानां व्यञ्जनानां संयोगः अस्ति सः स्वरः गुरुसंज्ञकः भवति। यथा कृष्ण इत्यस्य ऋकारात् परतः ष ण इत्यनयोः संयोगः अस्ति, अतः तस्मात् पूर्ववर्ती ऋकारः गुरुसंज्ञकः भवति। प्रतिपद्यं 4 पादाः भवन्ति इति उक्तम्। तत्र पादस्य अन्ते विद्यमानात् ह्रस्वस्वरात् परतः यदि व्यञ्जनमस्ति तर्हि सः ह्रस्वस्वरः अपि गुरुसंज्ञकः भवति। यथा रामम् इति पदं पादान्ते यदि अस्ति तर्हि तत्र मकारोत्तरवर्ती अकारः गुरुसंज्ञकः चिन्तनीयः। यदि पादान्ते ह्रस्वः स्वरः अस्ति तर्हि सः छन्दसः लक्षणस्य आवश्यकतानुसारेण कदाचित् गुरुसंज्ञकः कदाचित् च लघुसंज्ञकः भवति। अर्थात् गुरुत्वे अपेक्षिते गुरुसंज्ञकः, लघुत्वे अपेक्षिते च लघुसंज्ञकः भवति इत्यर्थः। छात्राः अवशिष्टः सर्वः अपि स्वरः लघुसंज्ञकः भवति। चिह्नं। छात्राः उपरि लघुगुरुविषये विवरणं कृतम्। तयोः बोधः येषां द्वारा भवति ते आकृतिविशेषाः एव अत्र चिह्नपदेन ज्ञातव्याः। यथा खण्डाकारः
इदं गुरोः चिह्नं पूर्णविरामः इदं च लघोः चिह्नम् इति व्यवस्था। दक्षिणप्रदेशेषु गुरोः चिह्नम् आधिक्येन कैपिटल् यू इति दृश्यते। गणाः छात्राः यथा लोके व्ययनिमित्तं रूप्यकाणाम् 1, 2, 5, 10, 20, 50 शतादिभेदेन विभागः कल्पितः अस्ति, तथैव छन्दश्शास्त्रेऽपि शब्दानां व्ययनिमित्तम् अर्थात् शब्दानां प्रयोगनिमित्तं त्रयाणाम् अक्षराणाम् 8 वृत्तगणाः कल्पिताः सन्ति। ते च यथा यगणः, मगणः, तगणः, रगणः, जगणः, भगणः, नगणः, सगणः च। एतेषां गणानां स्वरूपस्य बोधनाय यमाताराजभानसलगम् इति सूत्ररूपं प्रसिद्धम् अस्ति। छात्राः अत्र यमाताराजभानसलगम् इत्यत्र यकारादारभ्य सकारपर्यन्तं प्रत्येकम् अक्षरं गणसूचकम् अस्ति। अर्थात् य यगणः, मा मगणः, ता तगणः, रा रगणः, ज जगणः, भा भगणः, न नगणः, स सगणः। त्रयाणाम् अक्षराणां गणः भवति इति तु उक्तमेव। तर्हि तत्र यगणादिषु गणेषु त्रीणि अक्षराणि कानि? अस्य ज्ञानाय अपि यमाताराजभानसलगम् इत्येतदेव स्वीकुर्मः। तत्र यः गणः इष्टः ततः 3 अक्षराणि स्वीकरणीयानि। यथा यगणः इष्टः तत्र यमाता इति 3 अक्षराणि स्वीकृतानि। तत्र य इत्यत्र अ लघुसंज्ञकः अस्ति, मा ता इत्यत्र तु गुरुसंज्ञकः आ अस्ति। एतेन यगणे क्रमेण लघु गुरु गुरु च अक्षराणि भवन्ति इति ज्ञातव्यम्। द्वितीयम् अक्षरं किं? मा इति। मा अर्थात् मगणः। तस्य 3 अक्षराणि कानि? मातारा इति। अत्र क्रमेण 3 गुरु अक्षराणि भवन्ति। एवमेव रगणः राजभा अर्थात् गुरु लघु गुरु। जगणः जभान अर्थात् लघु गुरु लघु। भगणः भानस अर्थात् गुरु लघु लघु। नगणः नसल अर्थात् लघु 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 इति। छात्राः गणस्य अभ्यासः सम्यक्तया करणीयः, यतः पद्यानां रचनायां गणज्ञानं प्रमुखं भवति। यया भाषया अस्माभिः व्यवहारः क्रियते तस्यां भाषायां प्रयुज्यमानानां पदानाम् अक्षराणि दृष्ट्वा वयं गणानाम् अभ्यासं कर्तुं शक्नुमः। यथा मालिनी इति कस्याश्चित् नाम अस्ति। अत्र गुरु लघु गुरु इति अक्षराणि क्रमेण सन्ति। कः गणः अस्ति अत्र? रगणः खलु? अधुना अहं पृच्छामि, भवन्तः वदन्तु। भगिनी इत्यत्र कः गणः? सम्यक्, सगणः। एवमेव अभ्यासेन गणज्ञानं सम्पादनीयम्। अयमत्र सारः। छात्राः अत्र गणनाम बोधकशब्दाः चिह्नानि इति क्रमः अस्ति। यथा यगणः गणनाम यगणः, बोधकशब्दाः इत्यत्र यमाता, चिह्नानि लघु गुरु गुरु। एवमेव सर्वत्र मगणः मातारा गुरु गुरु गुरु। तगणः ताराज
गुरु गुरु लघु रगणः राजभा गुरु लघु गुरु जगणः जभान लघु गुरु लघु भगणः भानस गुरु लघु लघु नगणः नसल लघु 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 सगणः सलगम लघु लघु गुरु छन्दांसि कति। छात्राः प्रस्तारक्रमेण छन्दांसि लक्षशः भवितुम् अर्हन्ति इत्यतः छन्दसां संख्या इदमित्थन्तया वक्तुं न शक्यते, परन्तु लौकिकसंस्कृतकाव्यपरम्परायाम् आदिकाव्यरामायणतः आरभ्य अद्यपर्यन्तं रचितेषु काव्येषु 28 छन्दसाम् एव आधिक्येन प्रयोगः कृतः अस्ति। तानि छन्दांसि यथा अनुष्टुप्, आर्या, इन्द्रवज्रा, उपेन्द्रवज्रा, उपजातिः, रथोद्धता, वंशस्थं, वसन्ततिलका, मालिनी, शिखरिणी, हरिणी, पृथ्वी, मन्दाक्रान्ता, शार्दूलविक्रीडितं, स्रग्धरा, वैतालीयं, वियोगिनी अर्थात सुंदरी, उपगीत्यार्या, पुष्पिताग्रा, द्रुतविलंबितं, प्रहर्षिणी, प्रमिताक्षरा, विलंबिता, मंजुभाषिणी, रुचिरा, शालिनी, औपच्छन्दसिकः, स्वागता च इति। किरातार्जुनीय महाकाव्यस्य प्रथमे सर्गे प्रयुक्तानि छन्दांसि। छात्राः प्रकृते अस्मिन् ग्रन्थे वंशस्थं, मालिनी, पुष्पिताग्रा इति त्रयाणां छन्दसां प्रयोगः कृतः अस्ति। वयमधुना एतेषां त्रयाणां छन्दसां संक्षेपेण अभ्यासं करिष्यामः। छात्राः एतेषां छन्दसां यानि लक्षणानि भवन्ति तानि एव एतेषाम् उदाहरणानि अपि भवन्ति। अर्थात् लक्षणस्य समन्वयः प्रथमं तस्मिन् लक्षणे एव, ततः परं वयं ग्रन्थस्थम् उदाहरणं द्रक्ष्यामः। अन्यानि अनेकानि उदाहरणानि अस्माभिः ग्रन्थान्तरेषु द्रष्टव्यानि भविष्यन्ति। वंशस्थम् अस्य लक्षणं जतौ तु वंशस्थमुदीरितं जरौ। छात्राः अस्माभिः पूर्वमेव उक्तं यत् लक्षणम् एव लक्षणस्य प्रथमम् उदाहरणं भवति इति। यतः पद्यं चतुष्पदी भवति, अर्थात् तत्र 4 पादाः भवन्ति, अतः लक्षणस्य अपि यदा वयं चतुर्वारम् उच्चारणं कुर्मः तदा तत् पद्यम् इव भवति। यथा अत्र लक्षणं चतुर्वारं वदामः, जतौ तु वंशस्थमुदीरितं जरौ, जतौ तु वंशस्थमुदीरितं जरौ। अर्धश्लोकः जतौ तु वंशस्थमुदीरितं जरौ, जतौ तु वंशस्थमुदीरितं जरौ। पूर्णः श्लोकः। अस्य लक्षणस्य अर्थः यस्मिन् वृत्ते 12 अक्षराणि भवन्ति तथा च यत्र प्रत्येकम् अपि पादेषु यदि क्रमेण जगणः, तगणः, जगणः, रगणश्च भवन्ति तर्हि तद्वृत्तं वंशस्थं भवति। यथा लक्षणम् अस्माभिः उक्तमेव, तत्र आरम्भे लघुगुरुविचारः कर्तव्यः। ज इत्यत्र अकारः कीदृशः? ह्रस्वः, अतः लघु। तौ इत्यत्र औ दीर्घः, अतः गुरु। तु इत्यत्र उ ह्रस्वः, अतः लघु। वम् इत्यत्र अकारे अनुस्वारः, अतः अनुस्वारेण युक्तः इति कारणेन गुरु। श इत्यत्र यः अकारः सः अपि गुरुसंज्ञकः। किमर्थं? यतः अग्रे सकार थकारयोः संयोगः अस्ति। थकारे अकारः लघु, मकारे उकारः लघु, दकारोत्तरवर्ती ईकारः गुरु, रेफे इकारः लघु। तम् इत्यत्र अकारः अनुस्वारेण युक्तत्वात् गुरु।
जकारे अकारः लघु, रौ इत्यत्र औ गुरु, एवं चिन्तनीयं। त्रयाणाम् अक्षराणां गणः भवति इति उक्तमस्ति। तर्हि लघु गुरु लघु इत्युक्ते जभान जगणः। ततः परं त्रीणि अक्षराणि, तर्हि गुरु गुरु लघु अस्ति, तर्हि ताराज तगणः। पुनः जभान लघु गुरु लघु, पुनः अन्ते गुरु लघु गुरु इत्युक्ते राजभा रगणः। एवमेव सर्वत्र भवद्भिः अभ्यासः करणीयः। ग्रन्थस्थम् उदाहरणं पश्यामः। प्रथमः श्लोकः मङ्गलश्लोकः। श्रियः कुरूणामधिपस्य पालनीं प्रजासु वृत्तिं यमयुङ्क्त वेदितुं सवर्णिलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः। अत्र भवद्भिः आरम्भे लघुगुरुविचारः कर्तव्यः। अनन्तरं त्रयाणाम् अक्षराणाम् एकः गणः चिन्तनीयः। तदा तत्र भवन्तः द्रक्ष्यन्ति सर्वत्रापि नाम पादचतुष्टये अपि जतौ तु वंशस्थमुदीरितं जरौ इत्यत्र या स्थितिः अस्ति सा एव स्थितिः तत्र भविष्यति। अधुना मालिनी छन्दः पठामः। तस्याः लक्षणं ननमययुतेयं मालिनी भोगिलोकैः। अर्थात् अस्मिन् वृत्ते प्रतिपादं 15 अक्षराणि भवन्ति। नगण नगण मगण यगण यगणैः युता मालिनी भवति, भोगिलोकैश्च यतिः भवति। अर्थात् यस्य वृत्तस्य 4 अपि पादेषु क्रमेण यदि नगण नगण मगण यगण यगणाः स्युः तर्हि तत्र मालिनी नाम वृत्तं भवति। अत्र लक्षणे यतिसूचकौ भोगिलोकौ शब्दौ स्तः। भोगिनः तक्षकादयः सर्पाः, एते 8 प्रसिद्धाः सन्ति। लोकास्तु 7 प्रसिद्धाः सन्ति। अतः अष्टमे सप्तमे च वर्णे यतिः कल्पनीया भविष्यति। अधुना लक्षणं पश्यामः। पूर्वमेव वयम् उक्तवन्तः यत् यदा वयं लक्षणं 4 वारं पठामः तदा तद् लक्षणमेव पद्यं भवति। यथा ननमययुतेयं मालिनी भोगिलोकैः, ननमययुतेयं मालिनी भोगिलोकैः। अर्धश्लोकः। ननमययुतेयं मालिनी भोगिलोकैः, ननमययुतेयं मालिनी भोगिलोकैः। अधुना पूर्णः श्लोकः जातः। अत्र आरम्भे भवद्भिः लघुगुरुविचारः कर्तव्यः। ततः परं त्रयाणां गणः कर्तव्यः। ततः परं तत्र द्रष्टव्यं तत्र क्रमेण किं दृश्यते। आरम्भे नगणद्वयं, ततः परं मगणः, ततः परं यगणद्वयम् इति तत्र क्रमः भविष्यति। ग्रन्थस्थम् उदाहरणं पश्यामः। विधिसमयनियोगाद्दीप्तिसंहारजिह्वं शिथिलवसुमगाधे मग्नमापत्पयोधौ रिपुतिमिरमुदस्योदीयमानं दिनादौ दिनकृतमिव लक्ष्मीस्त्वां समभ्येतु भूयः। अत्रापि आरम्भे लघुगुरुविचारः कर्तव्यः। ततः परम् अत्र 4 अपि पादेषु भवन्तः द्रक्ष्यन्ति अत्र किमस्ति नगणः नगणः मगणः यगणः यगणः इत्येव अस्ति। अधुना पुष्पिताग्रां पठामः। छात्राः पुष्पिताग्रा छन्दसः लक्षणं यस्मिन् पद्ये अन्वेति तत् अर्धसमवृत्तं भवति। अस्य लक्षणं तु अयुजिनयुगरे फतो यकारो
युजि च नजौ जरगाश्च पुष्पिताग्रा। अर्थात यस्य पद्यस्य विषमे पादे अर्थात प्रथमे तृतीये च पादे क्रमेण नगणद्वयं रगणः यगणश्च भवति, तथा च समे पादे अर्थात द्वितीये चतुर्थे च पादे क्रमेण नगणः जगणः जगणः रगणः गुरुश्च भवति, तत्र पुष्पिताग्रा इति छन्दः भवति। छात्राः, अत्र अस्माभिः लक्षणं चतुर्वारं न वक्तव्यं, द्विवारमेव वक्तव्यं, यतः अत्र पादद्वयस्य लक्षणम् एकत्र उक्तमस्ति। अतः कथं वक्तव्यम्? अयुजि न युगरे फतो यकारो युजि च नजौ जरगाश्च पुष्पिताग्रा। अयुजि न युगरे फतो यकारो युजि च नजौ जरगाश्च पुष्पिताग्रा इति श्लोकः। लक्षणसमन्वयप्रकारस्तु पूर्ववदेव, नाम आरम्भे गणविचारः कर्तव्यः, ततः परं समपादः विषमपादः कः इति द्रष्टव्यं, समे पादे के नियमाः विषमे पादे के नियमाः ते द्रष्टव्याः, ततः परं लक्षणसमन्वयः कर्तव्यः। ग्रन्थस्थम् उदाहरणं पश्यामः। न समयपरिरक्षणं क्षमन्ते निकृतिपरेषु परेषु भूरिधाम्नः अरिषु हि विजयार्थिनः क्षितीशा विदधति सोपधि संधि दूषणानि। छात्राः, अस्माकं प्रकृते ग्रन्थे 45तमं पद्यमेव पुष्पिताग्रा वृत्तयुतम् अस्ति। अन्यानि उदाहरणानि अस्माभिः ग्रन्थान्तरेषु द्रष्टव्यानि भवन्ति। श्रीमद्भागवतमहापुराणस्य भीष्मस्तुतिः प्रसिद्धा अस्ति, तत्रापि पुष्पिताग्रा एव छन्दः अस्ति। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भव प्रवाहः। तत्र स्तुतेः प्रथमः श्लोकः। एवमेव अन्यत्रापि द्रष्टुं शक्नुमः। मित्राणि, छन्दसां विषयः यद्यपि विशालः अस्ति, गभीरः अस्ति, अस्माकं प्रकृते ग्रन्थे त्रयाणां छन्दसाम् एव प्रयोगः अस्ति इति कारणेन वयं संक्षेपेण छन्दसां चर्चां कृतवन्तः। इतोपि छन्दसां विषये वयं यदि अधिकं ज्ञातुमिच्छामः तर्हि छन्दोमञ्जरी, वृत्तरत्नाकरादयः ये ग्रन्थाः अधुना पाठ्यक्रमे लभ्यन्ते, ते ग्रन्थाः अस्माभिः पठनीयाः। अग्रिमे पाठे वयं पुनः मेलिष्यामः। धन्यवादः। नमो नमः।